न भूमिर्न तोयम् न तेजो न वायुः न कम् नेन्द्रियम् वा न तेषां समूहः अनैकान्तिकत्वात् सुषुप्त्येकसिद्धः तदेको वशिष्ठ शिवः केवलोऽहम् न वर्ण न वर्ण श्रमाचार धर्मः न मे धारण ध्यान योगादयोऽपि अनात्माश्रयाहं ममाद्यासहानात् तदेको वशिष्ठ शिवः केवलोऽहम् न माता पिता वा न देवा न लोकः न वेदा न यज्ञान तीर्थं ब्रुवन्ति सुषुप्तौ निरस्ताति शून्यात्मकत्वात् तदेको वशिष्ठ शिव केवलोऽहम् न सांख्यं न शैवं न तत्पाञ्चरात्रम् न जैनं न मीमांसके धर्मतां वा विशिष्टानुभूत्य विशुद्धात्मकत्वात् तदेको वशिष्ठ शिव केवलोऽहम् न चोर्ध्वं न चादो न चान्तार्न बाह्यम् न मद्यं न तीयज्ञपूर्वापराधिक् वियद्व्यापकत्वादखण्डैकरूपः तदेको वशिष्ठ शिवः केवलोऽहम् न शुक्लं न कृष्णं न रक्तं न पीतम् न कुब्जं न पीनं न ह्रस्वं न दीर्घम् अरूपं तथा ज्योतिकाराकतत्वात् तदेको वशिष्ठ शिवः केवलोऽहम् न शास्त्रं न शास्त्रं न शिष्यो न शिक्षा न च त्वं न चाहं न चायं प्रपञ्चः स्वरूपावबोधो विकल्पासहिष्णुः तदेको वशिष्ठ शिवः केवलोऽहम् न जाग्रान्न मे स्वप्नको वा सुषुप्तिः न विश्वो न वा त्यैजसप्राज्ञको वा अविद्यात्मकत्वत्रयाणां तुरीयः तदेको वशिष्ठ शिवः केवलोऽहम् अपि व्यापकत्वात् हितत्वप्रयोगात् स्वतःसिद्धभावादनन्याश्रयात्वात् जगत्तु च मे तत्समस्तं तदन्यत् तदेको वशिष्ठ शिवः केवलोऽहम् न चैकं तदन्यत् द्वितीयं कुत स्यात् न वा केवलत्वं न चाकेवलत्वम् न शून्यं न चाशून्य मद्वैतकत्वात् कथं सर्ववेदान्तसिद्धं ब्रवीमि कथं सर्ववेदान्तसिद्धं ब्रवीमि कथं सर्ववेदान्तसिद्धं ब्रवीमि।